ईश्वरं परमं तत्त्वमधिमध्यान्तवर्जितम् आधारं सर्वभूतानामनाधारमविक्रियम् अनन्तानन्दबोधाम्बुनिधिमद्भुतविक्रमम् अम्बिकापतिमीशानमनीशं प्रणमाम्यहम्। एकदा मुनयः सर्वे द्वारकां द्रष्टुमागतः वासुदेवं च सोत्कण्ठा कृष्णदर्शनलालसाः सः। ततः स भगवान् प्रीतः पूजां चक्रे यथाविधि तेषामाशिस्ततो गृह्य बहुमानपुरःसरम्। पृष्टः कथयामास कुमारप्रभवं च यत् चरितं भूमिभारघन्नं लोकानन्दकरं परम्। मार्कण्डेयमुखाः सर्वे माध्याह्निकक्रियोत्थिताः कृष्णस्नानमथो चक्रे मृदक्षतकुशादिभिः सूर्योपस्थानसन्ध्या च स्मृतिधर्ममनुस्मरन् शिवपूजां ततः कृष्णो गन्धपुष्पाक्षतादिभिः चकार विधिवद्भक्त्या नमस्कारयुतां शुभाम्। जय शङ्कर सोमेश रक्ष रक्षेति चाब्रवीत्। जजाप शिवसाहस्रं भक्तिमुक्तिप्रदं विभोः अनन्यमानस शान्तः पद्मासनगतः शुचिः। ततस्ते विस्मयापन्ना दृष्ट्वा कृष्णविचेष्टितम् मार्कण्डेयो वदत् कृष्णं बहुशो मुनिसम्मीतम्। त्वं कृष्णः कमलाकान्तः परमात्मा जगद्गुरुः भवत्पूज्यः कथं शम्भुरेतत्सर्वं वदस्व मे। साधु साधु मुने पृष्टं हिताय सकलस्य च अज्ञातं तव नास्त्येव तथापि च वदाम्यहम्। दैवतं सर्वलोकानां सर्वकारणकारणं ज्योतिर्यत्परमानन्दं सावधानमति शृणु। विश्वसाधनमीशानं गुणातीतमजं परं जगतस्थस्थुषो ह्यात्मा मम मूलं महामुने। यो देवः सर्वदेवानां ध्येयः पूज्यः सदाशिवः स शिवः स महादेवः शङ्करश्च निरञ्जनः। तस्मान्नान्यः परो देवस्त्रिषु लोकेषु विद्यते सर्वज्ञः सर्वगः शक्तः सर्वात्मा सर्वतोमुखः। पठ्यते सर्वसिद्धान्तैर्वेदान्तैर्यो मुनीश्वर तस्मिन् भक्तिर्महादेवे मम धातुश्च निर्मल। महेशः परमं ब्रह्म शान्तसूक्ष्मः परात्परः सर्वान्तरः सर्वसाक्षी चिन्मयस्तमसः परः। निर्विकल्पो निराभासो निस्सङ्गो निरुपद्रवः निर्लेपः सकलाध्यक्षो महापुरुष ईश्वरः। तस्य चिच्छा भवत्पूर्वं जगत्स्थित्यन्तकारिणी वामाङ्गादभवं तस्य सोहो विष्णुरिति स्मृतिः। जनयामास धातारं दक्षिणाङ्गात् सदाशिवः मध्यतो रुद्रमीशानं कालात्मा परमेश